ब्रह्मपुराणम् एकोनत्रिंशदधिकद्विशततमोऽध्यायः व्यासमुनिसंवादे विष्णुभक्तिहेतुकथनम्। मुनय ऊचुः श्रुतं फलं गीतिकाया अस्माभिः सुप्रजागरे कृष्णस्य येन चाण्डालो गतोऽसौ परमां गतिं यथा विष्णौ भवेद्भक्ते तन्नो ब्रूहि महामते तपसा कर्मणा येन श्रोतुमिच्छाम साम्प्रतम्। व्यास उवाच शृणुध्वं मुनिशार्दूलाः प्रवक्ष्याम्यनु पूर्वशः यथा कृष्णे भवेद्भक्तिः पुरुषस्य महाफला। संसारेऽस्मिन् महाघोरे सर्वभूतभयावहे महामोहकरेण्रूणां नानाधुक् शताकुले त्रियज्ञोणि सहस्रेषु जायमान पुनः पुनः कथञ्चिल्लभते जन्म देहि मानुष्यकं द्विजाः। मानुषत्वेऽपि विप्रत्वं विप्रत्वेऽपि विवेकिता विवेकाद्धर्म बुद्धिस्तु बोध्यातु श्रेयसां ग्रहः। यावत् पापक्षयं पुंसां न भवेज्जन्म सञ्चितं तावन्न जायते भक्तिर्वासुदेवे जगन्मये। तस्माद् वक्ष्यामि भुवि प्राप् कृष्णे यथा भवेत् अन्यदेवेषु या भक्तिः पुरुषस्येह जायते। कर्मणा मनसा वाचा तद्गतेनान्तरात्मना तेन तस्य भवेद्भक्तिर्यजने मुनिः सत्तमाः। करोति ततो विप्रा भक्तिं चाग्ने समाहितः तुष्टे हुता शने तस्य भक्तिर्भवति भास्करे। पूजां करोति सततम् आदित्यस्य ततो द्विजाः प्रसन्ने भास्करे तस्य भक्तिर्भवति शंकरे। पूजां करोति विधिवत् सत्तु शंभो प्रयत्नतः तुष्टे त्रिलोचने तस्य भक्तिर्भवति केशवे। संपूज्य तं जगन्नाथं वासुदेवाक्यमव्ययम् ततो भुक्तिं च मुक्तिं च सप्राप्नोति द्विजोत्तमाः। मुनय ऊचुः अवैष्णवा नरा एतो दृश्यन्ते च महामुने किं ते विष्णुं नार्चयन्ति ब्रूहि तत्कारणं द्विज। व्यास उवाच द्वौ भूतसर्गौ विख्यातौ लोकेऽस्मिन् मुनिसत्तमाः आसुरश्च तथा दैवः पुरा स्रष्टः स्वयंभुवा। दैवीं प्रकृतिमासाद्य पूजयन्ति ततोच्युतम् असुरीं योनिमापन्ना दोषयन्ति नराहरिम्।
मायया हत विज्ञाना विष्णोस्ते तो नराधमाः अप्राप्य तम हरिं विप्रास्ततो यान्त्यधमां गतिम् तस्य या गह्वरी माया दुर्विज्ञेया सुरासुरैः महामोहकरीन्द्रोणां दुस्तरा चाकृतात्मभिः मुनय ऊचुः इच्छामस्ता महामायां ज्ञातुं विष्णो सुदुस्तरां वक्तुमर्हसि धर्मज्ञ परं कौतूहलं हिनः व्यास उवाच स्वप्नेन्द्रजालसङ्काशा माया सा लोककर्षणी कः शक्नोति हरेर्माया ज्ञातुं तां केशवद्रुते या वृत्ता ब्राह्मणस्यासीन् मायार्थे नारदस्य च विडम्बनां तु तां विप्राः शृणुध्वं गदतो मम प्रागासीन्नृपति श्रीमान् आग्निध्र इति विश्रुतः नगरे कामदमनस्तस्याथ तनयः शुचिः धर्मारामा क्षमाशीलः पितृशुश्रूषणे रतः प्रजानोरञ्जको दक्षः श्रुतिशास्त्रकृतश्रमः पितास्य त्वकरोद्यत्नं विवाहाय न चैच्छथ तं पिता प्राह किमिति निच्छसे दारसङ्ग्रहम् सर्वमेतत् सुखार्थं हि वाञ्छन्ति मनोजा किल सुखमूला हि दाराश्च तस्मात् तं समाचर सपितुर्वचनं श्रुत्वा तूष्णीमास्ते च गौरवात् मुहुर्मुहुस्तं च पिता चोदयामास भूद्विजाः अथासौ पितराः तात्तत्नामानुरूपता मया समाश्रिता व्यक्ता वैष्णवी परिपालिनी तं पिता प्राह संगम्य नैष धर्मोऽस्ति पुत्रक न विधार इतव्या स्यात् पुरुषेण विपश्चिता कुरु मद्वचनं पुत्र प्रभुरस्मि पिता तव मा निमज्जकुलं मह्यं नरके सन्ततिक्षयात् सहितं पितुरादेशं श्रुत्वा प्राह सुतो वशी प्रीतः संस्मृत्य पौराणी संसारस्य विचित्रता पुत्रवाच शृणुतात वचो मह्यं तत्ववाक्यं सहेतुकं नामानुरूपं कर्तव्यं सत्यं भवति पार्थिव मया जन्म सहस्राणि जरा मृत्यु शतानि च प्राप्तानि धार संयोग वियोगानि च सर्वशः तृण गुल्मलतावल्ली सरीसृप मृगद्विजाः पशुस्त्री पुरुषाद्यानि प्राप्तानि शतशो मया गण किन्नर गन्धर्व
विद्याधर महोरगाः यक्षगुह्यकरं क्षांसे दानवापसर ससुराः नदीश्वर सहस्रं च प्राप्तं तत पुनः पुनः सृष्टस्तु बहुश सृष्टौ संहारे चापि संहृतः दारः संयोगयुक्तस्य ताते द्रोङ्मे विडम्बना इतस्तृतीये यद्धृत्रम् मम जन्मनि तच्छृणु इतस्तृतीये यद्वृत्तम् मम जन्मनि तच्छृणु कथयामि समासेन तीर्थमाहात्म्य सम्भवम् अतीत्य जन्माणि बहूनि तात नृदेव गंधर्व महोरगाणाम् विद्याधराणाम् खगकिन्नराणाम् जातो हि वंशे सुतपा महर्षिः ततो महाभूत चला हि भक्तेर् जनार्दने लोकपतो मधुग्ने व्रतोपवासैर्विविधैश्च भक्त्या संतोषितश्चक्र गदास्त्रधारी तुष्टोऽभ्यगात् पक्षीपतिं महात्मा विष्णुः समारुह्य वरप्रदो मे प्राहोच्च शब्दं प्रियतां द्विजाते परोहियं वाञ्छसि तं प्रदास्ये ततोऽहमुच्ये हरिमीषितारम् तुष्टोऽसि चेत्केशव तद्वृणोमि या सा त्वदीया परमा हि माया तां वेत्तुमिच्छामि जनार्दनोऽहम् अथा ब्रवीन्मे मधुकैटभारिः किं ते मया ब्रह्मन् मायया वै किं ते तया ब्रह्मन् मायया वै धर्मार्थकामानि ददानि तुभ्यं पुत्राणि मुख्याणि निरामयत्वम् ततो मुरारिं पुनरुक् वानहम् भूयोर्थधर्मार्थ जिगीषितैव यत् माया तवे मामिह वेत्तुमिच्छे ममाद्यतां दर्शय पुष्करक्ष ततोऽभ्युवाचाथ नृसिंहमुख्यः श्रीश प्रभुर्विष्णोरिदं वचो मे विष्णुरुवाच मायामदीयां न हि वेत्ति कश्चिन् न चापि वा वेत्स्यति कश्चिदेव पूर्वं सुरर्षिर्द्विजनारदाख्यो ब्रह्मात्मजोऽभून्मम भक्तियुक्तः तेनापि पूर्वं भवता यथैव संतोषितो भक्ति मता हि तद्वत् वरं च दत्तं गतवानहं च सच्चापि वव्रे वरमेतदेव निवारितो मामति मूढभावात् भवान् यथैवं मृतवान् वरं च ततो मयोक्तोऽम्भसि नारदत्वम् मायां हि मे वेत्स्यसि सन्निमग्नः ततो निमग्नोऽम्भसि नारदोऽसौ कन्या बभौ काशीपते सुशीला तां यौवनाड्यामथ चारुधर्मिणे विदर्भराज्ञस्त
तनयाय वैददो स्वधर्मणे सोपि तया समितः तिषेव कामानतोलान् महर्षिः स्वर्गे गते सोपि तरि प्रतापवान् राज्यं क्रमायातमवाप्य हृष्टः विदर्भराष्ट्रं परिपालयानः पुत्रै सपौत्रैर्बहुभिर्वृतोऽभूत् पुत्रै सपौत्रैर्बहुभिर्वृतोऽभूत् अथा भवद्भूमिपते सुधर्मणः काशीश्वरेणाथ समं सुयुद्धम् तत्र क्षयं प्राप्य सपुत्रपौत्रं विदर्भराट् काशीपतिश्च युद्धे तत सुशीला पितरं सपुत्रं ज्ञात्वा पतिं चापि सपुत्रपौत्रं पुराद्विनिसृत्य रणावणिं गता दृष्ट्वा सुशीला कदनं महान्तं भर्तुर्बले तत्र पितुर्बले च दुःखान्विता सा सुचिरं विलप्य जगाम सा मातर मार्तरूपा भ्रातॄन् सुतान् भ्रातृसुतान् सपौत्रान् भर्तारमेषा पितरं च गृह्य महाश्मशाने च महाचितिं सा कृत्वा हुताशं प्रददौ स्वयं च यदा समिद्धो हुतभुग् बभूव तदा सुशीला प्रविवेश वेगात् धापुत्र इति ब्रुवाणा तदा पुनः सा मुनिर्नारदोऽभूत् सच्चापि वह्नी स्फटिका मलाभः पूर्णं सरोभूधत चोत्तार तस्याग्रतो देव वरस्तु केशवः प्रहस्य देवर्षे मुवाच नारदम् कस्ते तु पुत्रो वद मे महर्षे मृतं च कं शोचसि नष्ट बुद्धिः व्रीढान्वितो भूदथ नारदोऽसौ ततोऽहमेनं पुनरेव चाह इति दृशा नारद कष्टरूपा माया मदीया कमलासनाद्यैः शक्यानुवेत्तुं समहीन्द्ररुद्रैः शक्यानवेत्तुं समहीन्द्ररुद्रैः कथं भवान् वेत्स्यते दुर्विभाव्याम् सव्वाक्यमाकर्ण्य महामहर्षेर् उवाच भक्तिं मम देहि विष्णो प्राप्तेऽथ काले स्मरणं तथैव सदा च सन्दर्शनमीशतेऽस्तु यत्राहमार्थश्चितिमद्यरूढस्तत्तीर्थमस्त्वच्युत पापहन्त्रा अधिष्ठितं केशव नित्यमेव त्वया सहासं कमलोद्भवेन ततो मयोक्तो द्विजनारदोऽसौ तीर्थं सितो देहि चितिस्तवास्तु स्थास्यां यहं चात्र सदैव विष्णोर् महेश्वर स्थास्यति चोत्तरेण यदा विरञ्चेर्वदनं त्रिनेत्रः सच्चेत्स्यतेयं च ममोग्रवाचम् तदा कपालस्य तु मोचनाय स
समेष्यते तीर्थम् इदं त्वदीयम्। स्नातस्य तीर्थे त्रिपुरांतकस्य पतिष्यते भूमि तले कपालम्। ततस्तु तीर्थे ते कपाल मोचनम् ख्यातं पृथिव्यां च भविष्यते तत्। तदा प्रभृत्यम्बुद वाहनोऽसो न मोक्ष्यते तीर्थवरं सुपुण्यम्। न चैव तस्मिन् द्विजसंप्रचक्षते तत्क्षेत्रमुग्रं त्वत् ब्रह्मवध्या। यदा न मोक्षत्यमरारिहन्ता तत्क्षेत्रमुख्यं महदाप्तपुण्यम्। तदा विमुक्तेति सुरैरहस्यम् तीर्थं स्तुतं पुण्यधमव्ययाख्यम्। कृत्वा तु पापाणि नरो महान्ति तस्मिन् प्रविष्ट शुचिरप्रमादी। यदा तु मां चिन्तयते स शुद्धः प्रयाति मोक्षं भगवत् प्रसादात्। भूत्वा तस्मिन् रुद्र पिशाच संज्ञो योन्यन्तरे दुःखमुपाश्नुते सौ। विमुक्त पापौ बहुवर्ष पूगैर् विमुक्त पापो बहुवर्ष पूगैर् उत्पत्ति मायास्यति विप्रगेः। शुचिर्यतात्मास्य ततोऽन्तकाले रुद्रोहितं नारकमस्य कीर्तयेत्। इत्येवमुक्त्वा द्विजवर्य नारदं गतोऽस्मि दुग्धार्णवमात्मगेहम्। सच्चापि विप्रस्त्री दिवं चचार गन्धर्वराजेन समर्च्यमानः। एतत्त उक्तं ननुबोधनाय मायामदीया नहि शक्यते सा। ज्ञातुं भवानिच्छति चेत्ततोऽद्य एवं विषस्वाप्सु च वेत्सि येन। एवं द्विजातिर्हरिणा प्रबोधित भाव्यर्थयोगान्निममज्जतो ये। कोकामुके तात ततो हि कन्या चाण्डालवेश्मन्य भवद्विजः सह। रूपान्विताशील गुणोपपन्ना अवापसा यौवनमाससाद। चाण्डालपुत्रेण सुबाहुनापि विवाहिता रूप विवर्जितेन। पतिर्न तस्य हि मतो बभूव सा तस्य चैवाभिमता बभूव। पुत्रद्वयं नित्यम् हीनं बभूव कन्या च पश्चाद्बधिरा तथान्या। पतिर्दरिद्रस्त्वथ सापि मुग्धा नदी गता रोदिति तत्र नित्यम्। गता कदाचित् कलशं गृहीत्वा सान्तर्जलं स्नातु मत प्रविष्टा। यावद्विजोऽसौ पुनरेव तावत् चात्तक्रियायोगरतः सुशीलः। तस्या सभर्थात् चिरङ्गतेति द्रष्टुं जगामात नदीं सुपुण्यां। ददर्श कुम्भं न च तां तटस्थां ततोऽतिदुःखात् प्ररुरोदनादयन्। ततोऽन्धयुग्मं बधिरा च कन्या दुःखान्वितासौ समुपाजगाम।
ते वै रुदन्तं पितरं च दृष्ट्वा दुःखान्विता वै रुरुधुर्भृशार्ताः ततस्तपप्रच्च नदीतटस्थान् द्विजान् भवद्भिर्यदियोषिदेका दृष्टा तु तायार्थमुपद्रवन्ते दृष्टा तु तोयार्थमुपद्रवन्ते अख्यातते प्रोचोरिमां प्रविष्टा नदीं न भूयस्तु समुत्ततार एतावदेवेह समीहितं नः सत्तद्वचो घोरतरं निशम्य रुरोदशोकाश्रु परिप्लुताक्षः तं वै रुदन्तं ससुतं सकन्यं दृष्ट्वाहमार्तसुतरां बभूव आर्तिश्च मे भूधथ संस्मृतिश्च चाण्डालयोषाहमिति क्षितिश ततो ब्रवं तं नृपते मतङ्गं किमर्थमार्तेन हि रुद्यते त्वया तस्यानलाभो भविता ते मूर्ख्याद् अक्रन्दिते नेह वृथा हि किं ते स मामुवाचात्मज युग्ममन्धं कन्याचैका भधीरेयं तथैव कथं द्विजाते अधुनार्तमेतम् आश्वासयिष्येऽप्यथ पोषयिष्ये इत्येवमुक्त्वा स सुतैश्च सार्धं फुत्कृत्य फुत्कृत्य च रोदिति स्म यथा यथा रोदिति स श्वपाकस्तथा मे ह्यभवत्कृतापि ततोऽहमार्तं तु निवार्य तं वै स्ववंशवृत्तान्तमथा च चक्षे ततः स दुःखात् सह पुत्रकै संविवेश कोकामुखमार्तरूपः प्रविष्टमात्रे सलिले मतङ्गस्तीर्थप्रभावाच्च विमुक्तपापः विमानमारुह्य शशिप्रकाशं ययौ दिवं तत् ममोपपश्यतः तस्मिन् प्रविष्टे सलिले मृते च ममार्तिरासीदति मोहकर्त्री ममार्तिरासीदति मोहकर्त्री ततोऽतिपुण्ये नृपवर्यकोका जले प्रविष्टस्त्री दिवं गतश्च भूयो भवं वैश्यकुले यथार्थो जातिस्मरस्तीर्थवरप्रसादात् ततोऽति निर्विण्णमनागतोऽहं कोकामुखं संयत वाक्यचित्तः व्रतं समास्थाय कलेवरं स्वं संशोषयित्वा दिवमारुरोह तस्माच्युतस्वद्भवने च जातो जातिस्मरस्तात् हरिप्रसादात् सोऽहं समाराध्य मुरारिदेवं कोखामुखे त्यक्त शुभाशुभेच्छः इत्येवमुक्त्वा पितरं प्रणम्य गत्वा च कोखामुखमग्रतीर्थम् विष्णुं समाराध्य वराहरूपम् अवाप सिद्धिं मनुजर्षभोऽसौ
स काम धमन सह पुत्र पौत्र इतम स काम धमन सह पुत्र पौत्र कोखा मुखे तीर्थ भरे सुपुण्ये त्यक्त्वा तनुम दोष मयीं ततस्तु गतो दिवं सूर्य समैर्विमानैः एवं मयुक्ता परमेश्वरस्य मायासुराणामपि दुर्विचिन्त्य स्वप्नेन्द्रजाल प्रतिमा मुरे अरेर स्वप्नेन्द्रजाल प्रतिमा मुरारेर यया जगन्मोहमुपैति विप्राः यया जगन्मोहमुपैति विप्राः इति श्री ब्राह्मे महापुराणे एकोनत्रिंशदधिकद्विशततमोऽध्यायः।